सभा ट्रस्ट वेदभवनं सम्मानपत्रं श्रीमत् कांची कामकोटि पीठाधीश्वराणां श्रीमत् चंद्रशेखरेन्द्र सरस्वती श्रीपादानां आज्ञया प्रतिष्ठापितया सभया एतया प्रतिहायनं वेदाध्यापनैक निरताः विद्वांसः सम्माननीया इति संकल्पितरीत्या क्रोधिनाम संवत्सरे तेनाली वास्तव्याः वेदाध्यापन तत्पराः विद्वन्मूर्धन्याः वैदिकश्रेष्ठाः घन रत्नाकर इत्यादि बिरुदालंकृताः ब्रह्मश्री विष्णुभट्ट श्रीकृष्ण घनपाठिनः ब्रह्मश्री विष्णुभट्ट श्रीकृष्ण घनपाठिनः तेषां वेदसेवां तत्र च भूयसी सफलतां समवगत्य विस्मयभर भरितान्तरङ्गैः हर्षोत्कण्ठितहृदयैरस्माभिः आम्नाय वाचस्पतिः इति उपाधिना सप्रणति